श्रीमद् वाल्मीकि रामायणं किष्किंधा कांडं सप्तदशः सर्गः उरसि विदीर्णोपि शक्रदत्त माला प्रभावेन प्राणैस्तेजसा चाहीयमानो वाली रुषा रामं बहुविधं निनिन्द तत शरेनाभिहतो रामेण रणकर्कशः पपात सहसा वाली निकृत्त इव पादपः स भूमौ न्यस्त सर्वाङ्गस्तप्त काञ्चन भूषणः अपत देवराजस्य मुक्तरश्मिरिव ध्वजः अस्मिन् निपतिते भूमौ हर्युवृक्षाणां गणेश्वरे नष्ट चंद्रमिव व्योम नव्यराजत मेदिनी भूमौ निपतितस्यापि तस्य देहं महात्मनः न श्री जहाति न प्राणा न तेजो न पराक्रमः शक्रदत्तावरा माला कांचनी रत्न भूषिता ददार हरिमुख्यस्य प्राणांस्तेज श्रियं च सा सतया मालया वीरो हैमया हर्यूतपः संध्यानुगत पर्यन्तः पयोधर इवाभवत् तस्य माला च देहश्च मर्मद्गाती च यशरः त्रिदेवरचिता लक्ष्मीः पतितस्यापि शोभते तदस्त्रं तस्य वीरस्य स्वर्गमार्गप्रभावनं रामबाणासनाक्षिप्त मावहत् परमां गतिं तं तथा पतितं संख्ये गतार्च्छिषमिवानलं बहुमान्यच्छतं वीरं वीक्षमानं शनैरिव ययातिमिव पुण्यान्ते देवलोकादिहच्युतम् आदित्यमिव कालेन युगान्ते भुवि पातितं महेन्द्रमिव दुर्धर्षम् उपेन्द्रमिव दुस्सहं महेन्द्रपुत्रं पतितं वालिनं हेममालिनं व्यूढोरस्कं महाबाहुं दीप्तास्तं हरिलोचनं लक्ष्मणानुचरो रामो ददशोपसर्प च तं तथा पतितं वीरं गताचिषमिवानलं बहुमान्य च तं वीरं वीक्षमानं शनैरिव उपयातौ महावीर्यौ भ्रातरौ रामलक्ष्मणौ तं दृष्ट्वा राघवं वाली लक्ष्मणं च महाबलम् अब्रवीत् परुषं वाक्यं प्रश्रितं धर्मसंहितम् सभूमा वल्पते जेसुर्निहतो नष्टचेतनः अर्थसंहितया वाचा गर्वितं रणगर्वितं त्वं नराधिपतेः पुत्रः प्रतितः प्रियदर्शनः कुलीन सत्त्वसम्पन्नस्तेजस्वी चरितवद्व्रतः पराङ्मुखवधं कृत्वा कोत्र प्राप्तस्त्वया गुणः यदहं युद्धसंरब्धस्तत् कृते विध निधनं गतः कुलीन सत्त्वसम्पन्नस्तेजस्वी चरितव्रतः रामः करुणवेदी च प्रजानां च हिते रतः मानुक्रोशो महोत्साहः समयज्ञो दृढव्रतः इत्येतत् सर्वभूतानि कथयन्ति यशो भुवि दमः शमः क्षमा धर्मो धृतिः सत्त्वं पराक्रमः पार्थिनानां गुणा राजन् दण्डश्च अपकारिषु नान्गुणान् सम्प्रदार्याहम् अग्रयम् चाभिजनं तव तारया प्रतिषिद्धः संसुग्रीवेण समागतः नमामन्येन संरब्धं प्रमत्तं वेद्धुमर्हसि इति ते बुद्धिरुत्पन्ना बभूवा दर्शने तव सत्त्वां विनिहतात्मानं धर्मध्वजमधार्मिकं जाने पापसमाचारं तृणैकूपमिवावृतम् सतां मे वेषधरं पापं प्रच्छन्नमिव पावकं नाहं त्वामभिजानामि
धर्मच्छाम धर्मभ्याम भी संवृतम विषये वा पुरे वाते यदा पापं करोम्यहं न च त्वाम् अवजानेऽहं कस्मात् त्वं हस्य किल्बिषं फलमूलाशनं नित्यं वानरं वन गोचरं गामिहा प्रतिप्युद्यन्तम् अन्येन च समागतं त्वं नराधिपतेः पुत्रः प्रतीतः प्रियदर्शनः लिङ्गमप्यस्ति ते राजन् दृश्यते धर्मसंहितं कक्षत्रियकुले जातः श्रुतवान् नष्ट संशयः धर्मलिङ्गप्रतिच्छन्नः क्रूरं कर्म समाचरेत् त्वं राघवकुले जातो धर्मवानिति विश्रुतः अभव्यो भव्यरूपेण किमर्थं परिधावसे रामं रामदा सामदानं क्षमा धर्मः सत्यं द्युतिपराक्रमौ पार्थिवानां गुणा राजन् दण्डश्चाप्यपकारिषु वयं वनचरा राम मृगामूलफलाशिनः एषा प्रकृतिरस्माकं पुरुषस्त्वं नरेश्वर भूमिर्हिरण्यं रूपं च निग्रहे कारयाणि च तत्र कस्ते वने लोभो मदीयेषु फलेषु वा नयश्च विनयश्चोमौ चोभौ निग्रहानुग्रहावपि राजवृत्तिरसङ्कीर्णा न नृपा कामवृत्तयः त्वं तु कामप्रधानश्च कोपनश्चाजन्वस्थितः राजवृत्तेषु सङ्कीर्णः शरासनपरायणः न ते यपचित् चितिर्धर्मे नार्ते बुद्धिरवस्थिता इन्द्रियैः कामवृत्तः संकृष्यसे मनुजेश्वर हत्वा बाननः काकुत्स्थ मामिहानपराधिनं किं वक्ष्यसि सतां मध्ये कर्म कृत्वा जुगुप्सितं राजः ब्रह्म गोघ्नश्चोर प्राणिवधेरतः नास्तिकः परिवेतो च सर्वे निरयगामिनः सूचकश्च कदर्यश्च मित्रघ्नो गुरुतल्पगः लोकं पापात्मनामेते गच्छन्ते नात्र संशयः अधार्यं चर्मत्मे सद्भि रोमान्यस्ति च वर्जितम् अभक्ष्याणि च मांसानि त्वद्विधै धर्मचारिभिः पञ्च पञ्च नखा भक्ष्या ब्रह्मक्षत्रेण राघव शल्यकश्वाविदो गोधा शशः कूर्मश्च पञ्चमः चर्म चास्ति च मे राम न स्पृशन्ति मनीषिणः अभक्ष्याणि च मांसानि सोऽहं पञ्च नखोहतः तारया वाक्यमुक्तोऽहं सत्यं सर्वज्ञया हितं तदतिक्रम्य मोहेन कालस्य वशमागतः त्वया नातेन काकुत्स्थ न सनाता वसुन्धरा प्रमदाशीलसम्पूर्णा पत्येव च विधर्मणा षटो नैकृतिक शुद्रो मिथ्या प्रश्रितमानसः कथं दशरथेन त्वं जातः पापो महात्मनाम् छिन्न चारित्र्य कक्ष्येण सतां धर्मातिवर्तिना त्यक्तधर्माङ्कुशेनाहं निहतो रामहस्तिना अशुभं चाप्ययुक्तं च सतां चैव निहार्गितं वक्ष्यसे चेदृशं कृत्वा यद्भिः सह समागतः उदासीनेषु योऽस्मासु विक्रमोऽयं प्रकाशितः अपकारिषु ते राम नैवं पश्यामि विक्रमं दृश्य
विद्यमानस्तु युध्येत मया युधि नृपात्मज अद्य वैव स्वतं देवं पश्येत्स्वं निहतो मया त्वया दृश्येण रणे निहतोऽहं दुरासदः प्रसुप्तः पन्नगेनेव नरः पापवशं गतः सुग्रीवप्रियकामेन यदहं निहतस्त्वया मामेव यदि पूर्वं त्वम् एतद्धर्तमतो मचोदयः मैथिली महमेकाघ्वा तव चात्नीतवान् भवेः राक्षसं च दुरात्मानं तव भार्यापहारिणां कण्ठे बद्ध्वा प्रदद्यां ते निहतं रावणं रणे न्यस्तां सार सागरतो ये वा पाताले वापि मैथिलीम् आनयेयं तवादेशाच्छेताम् अश्वतरीमिव युक्तं यत्प्राप्नुयात् राज्यं सुग्रीवस्वर्गते मयि अयुक्तं यदधर्मेण त्वयाहं निहतो रणे काममेवं विदो लोकः कालेन विनियुज्यते क्षमं चेद् भवता प्राप्तम् उत्तरं साधु चिन्त्यताम् इत्येवमुक्त्वा परिशुष्कवक्त्रः शराभिघाता व्यतितो महात्मा समीक्ष्य रामं रविसन्निकाशम् तूष्णीं बभौ वानरराजसूनुः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे सप्तदशः सर्गः।